भवाय च रुद्राय च नमः शर्वाय च कुसुमये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः श्रवणे च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च विभीषणाय च नमो वीरस्तमाय च शुभदे च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेजाय च नमः शीघ्रियाय च शीघ्राय च नमः पूज्याय च वस्त्रज्ञाय च नमः श्रोत्स्याय च प्रीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वकल्पाय च नमो जघन्याय च बुद्धियाय च नमः सौम्याय च प्रतिसूर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वश्याय च श्रीरामचन्द्राय नमः। ओम दशरथात्मजाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् स्वाहा। श्रीरामचन्द्राय नमः। ओम दशरथात्मजाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् स्वाहा।